ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಾಖ್ಯಾಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯ ಏನಂ ಶ್ಲೋಕಂ ಜಾनीमः. ಶ್ಲೋಕಃ ಅತ್ರ ವರ್ತತೆ. ಆದಿತ್ಯಂ ಗಣನಾಥಂ ಚ ದೇವೀಂ ರುದ್ರಂ ಚ ಕೇಶವಂ ಪಂಚದೈವತಮಿತಿ ಪ್ರೋಕ್ತಂ ಸರ್ವಕಾರ್ಯೇಷು ಪೂಜಯೇತ್. ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಪದಚ್ಛೇದಂ ಪಶ್ಯಾಮः. ಆದಿತ್ಯಂ ಗಣನಾಥಂ ಚ ದೇವೀಂ ರುದ್ರಂ ಚ ಕೇಶವಂ ಪಂಚದೈವತಂ ಇತಿ ಪ್ರೋಕ್ತಂ ಸರ್ವಕಾರ್ಯೇಷು पूजयेत्. एतस्य अन्वयः एवं भवेत्. आदित्यं गणनाथं च देवीं रुद्रं केशवं च पञ्चदैवतम् इति प्रोक्तं सर्वकार्येषु पूजयेत्. पञ्चायतनपूजाक्रमः इति यः क्रमः ज्येष्ठैः श्रेष्ठैः महर्षिभिः उक्तः वर्तते, अपि च भगवत्पादैः शङ्कराचार्यैः अपि अस्मिन् विचारे प्रोक्तः वर्तते, स च पञ्चायतनक्रमः, पञ्चायतनपूजाक्रमः अत्यन्तश्रेष्ठः विशिष्टश्च भवति. सर्वकार्येषु एतान् पूजयेत् इति अत्र भावः. क्रमेण एते पूज्यन्ते. के ते? प्रप्रथमम् आदित्यः, द्वितीयः गणेशः गणनाथः, पुनश्च देवी, ततः रुद्रः, ततश्च केशवः अथवा नारायणः. एवं आदित्यः गणनाथः देवी रुद्रः केशवश्चेति पञ्चदैवतानि यानि भवन्ति तानि अस्माभिः सदा पूजनीयानि इति अत्र श्लोके भावः विद्यते. एवं सर्वकार्येषु एतेषां पूजनं भवेत् इत्यभिप्रायः अत्र अस्ति. अयं श्लोकः अनुष्टुप् छन्दसि विद्यते. आदित्यं गणनाथं च देवीं रुद्रं च केशवं पञ्चदैवतमिति प्रोक्तं सर्वकार्येषु पूजयेत्. एतस्य श्लोकस्य अभ्यासं कुर्वन्तु. पुनरेकं श्लोकं स्वीकृत्य आगमिष्यामि. तावत्पर्यन्तं शुभमस्तु. धन्यवादः.